श्री स्वामी समर्थ श्री राम आपणईक श्री श्रीगणेशा नम ओ अस्य श्रीराम रक्षा स्तोत्र मंत्र बुधकौशिक ऋषि श्री सीतारामचंद्रो देवता अनुष्टु छंद सीता शक्ति श्रीमदनुमान कीलकम श्रीरामचंद्र प्रीत्यर्थे राम रक्षा स्तोत्र जपे विनियोग अत ध्यान ध्यादा जानुबा धृतशरधनुषं बद्ध पद्मासनस्थ पीतम वासो वसानम नवकमलदल वामाङ्कारूढसीतामुखकमलमिलल्लोचनं नीरताभं नानालङ्कारदित्तं दत्ततमुरुजटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसा महापातकनाशनं। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासितूनधनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगद्रातु माविर्भूतमजं विभुं रामरक्षा पठेत प्राज्ञा पापग्निः सर्वकामदां शिरो मे राघव पातु भालं दशरात्मजा कौसल्येयोदृशो पातु विश्वामित्राप्रियश्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सला जिह्वाविद्यानिधि पातु कण्ठं भरतवन्दिता स्कन्दौ दिव्यायुध पातु भुजो भग्रेशकार्मुका करौ सीतापती पातु हृदयं जामदग्नजित् मध्यं पातु खनं धंसि नाभिं जाम्बवदाश्रया सुग्रीवेशकटी पातु शक्तिनि हनुमत्प्रभु उरुरघुत्तमपातु रक्षकुलविनाशकृत जा ेपा तो जंगे दश मुखात पादोंभीशन श्रीत पातरा पेताम रक्षाया सुति पटेत सचिरायु सुखी पुत्री विजयी विनयी भवेत पाताल भूतलोमच्चारिणश्श्छन्नचारिणा न द्रष्टुम शक्तास्े रक्षित राम नाम भी। राम भद्रेति राम चंद्रेति वह नरो न रौ न लिप्यते पापेर्भुक्तिमुक्ति विंदती जगज्जैत्रेकमंत्रेण ना रामनामाक्षित यकंटेधारयी तस्ताया वज्रपंजरनामीदम यो रावचं स्मरेत अव्याहताज्ञ लभते जयमंगल आदिथा स्वप्ने राम रक्षामि मंहर तथा प्राताह प्रबुद्ध बुधकौशिक आरामकल्पवृक्षाणां विराम सकलापदाम् अभिरामस्त्रीलोकानां रामं श्रीमानस्सन प्रभु तरुणोरूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चीरकृष्णाजिनाम्बरो फलमूलाशिनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथसहितो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वतनुष्मताम् रक्षाकुलनिहन्तारोत्राये तान्नो रघुत्तमो आतसज्जधनुषा विशुस्पृशावक्षया शुकसङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छतां सन्नद्धः कवची खड्गी चापवाणधरो युवा गच्छन्मनोरथोऽस्माकं रामं पातु स लक्ष्मणा रामोदाशरथिशूरो लक्ष्मणा बलि काकुस्तपुरुषपूर्णकौसल्ययोरघुत्तम वेदान्तवेदयज्ञेशपुराणपुरुषोत्तमः जानकी वल्लभ श्रीमा अमेयराक्रमाता जप न नि मदभक्त्रद्धयान्वता अश्वेधा पुण्य संप्राप्नोति न संशया रामं दुर्वादलक्षामं पद्माक्षं पीतवाससमं स्तुवन्ति नाम स्तुवन्ती नामभिधिर्वैर्नते संसारिनो रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुस्थं करुणार्णवं गुणनिधिं विप्रं प्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामा रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम, राम।, श्री राम, राम। भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणोवचसां गृह्णामि श्रीरामचन्द्रचरणो शिरसानमामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्र स्वामी रामो स्व रामचन्द्र सर्वस्वी रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरुतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुमंशनाथम् कारुण्यूप करुणाकरीरामचंद्र चरण प्रपदे मनोजव मारत तोल्यगं जितेन्द्रिम बुद्धिमता वरिष्ठ वातात्मज वा नुद्ध मुख्यम श्रीरामदूत चरण प्रपदे कूज राधुर राम, मधुराक्षर आविता शाका वंदे वामीकोकल आपदापहर्ताप लोकाराम श्रीराम भूयो भूयो नमा भर्जन बव बीजाज सुखसंपद तर्जनम यमदूतामी गर्जन रामो राजजमणिदा विजयते राम रमेश भजे रायता निशाचर्चमू राय तस्म रायण पररतर राम से रामस्य हम रामे चित्तलयस्तदा भवतु मे भो राम राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवराणने राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवराणने इति श्रीभुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं श्रीसीतारामचन्द्रार्पणमस्तु